नमस्ते। नमस्ते। नमः सर्वेभ्यः। अद्य मया सह नलिनी महोदया अस्ति। सापि इदानीं प्रारम्भकक्षां समापितवती। सम्यक् संस्कृतेन वाक्यानि रचयति। सा वाट्सप् मध्ये संस्कृतेन एव सन्देशं प्रेषयति। नलिनी महोदया, कृपया भवती स्वपरिचयं करोतु। नमो नमः। मम नाम नलिनी शङ्कर्। अहं मेल्बर्न् नगरे वसामि। अहं निवृत्त तन्त्रांश विशारदा तथा निवृत्त वित्त परामर्शिका अपि अस्मि। IT and Financial Planning। अधुना अहं वेदान्त अध्ययनं, वेद अध्ययनं, आयुर्वेद पठनं यथाशक्ति करोमि। उत्तमं, बहु सम्यक्। धन्यवादः। कथं भवती संस्कृतभाषायाम् आसक्तिः आगता? अहं दिल्ली महानगरे एकस्मिन् वैदिकपरिवारे जातवती। मम पिता मां संस्कृतश्लोकानि, पूजाविधिम्, आदिशङ्करस्य महात्म्यम् इत्यादि शिक्षितवान्। अहं दिल्ली नगरे DTA महाविद्यालये 500 वर्षेभ्यः पूर्वं भवत्याः जन्मस्य पूर्वम् अपि संस्कृतं, तमिळ् अपि पठितवती। अतः बाल्यकालेषु अपि मम रुचिः संस्कृतभाषायां, वेदेषु स्थापितवान्। बहु सम्यक्। भवती दिल्ली नगरे तत्रैव पठनं सर्वं कृतवती? आम् आम्। अस्तु अस्तु। इदानीं संस्कृतभाषा शिक्षणीया इति कापि प्रेरणा अभवत्? अहं विवाह अनन्तरम् अहं सिड्नी नगरे निवासं कृतवती। तत्र बहवः संस्थाः, उदाहरणतया रामकृष्ण मिशन्, चिन्मया मिशन्, श्री वेङ्कटेश्वर टेम्पल् सन्ति। तेन सत्सङ्गेन मम संस्कृतप्रेमम् अपि भारतीयसंस्कृति सततं। परन्तु मम व्याकरणं वार्तालापं कर्तुं शक्तिः दुर्बलम् अभवत्, सन्दर्भ अभावात्। अधुना अहं वेद अध्ययनं करोमि। वेद अध्ययनं कर्तुं दोषरहितपारायणम् अति आवश्यकम्। तो मम व्याकरणं किञ्चित् दुर्बलम् अस्ति। महाप्राणम्, अल्पप्राणं, सन्धि, पदविच्छेदम्, उच्चारणं, फिनिटिक्स् अति आवश्यकम्। सो एतत् कारणात् अहं संस्कृतं पुनरुद्धारणाय भवत्याः कक्षायाः मिलितम्। बहु सम्यक्। कुत्र भवती वेदाध्ययनं करोति? अहम् आन्लैन् करोमि। चल्लकारे ब्रदर्स् स्कूल् माध्यमेन अहम् आन्लैन् पठामि। शान्तलारामಯ್య तया सह पठति वा? नो, एतत् सिन्दूरा मैम्। सिन्दूरा इति? ओ अस्तु अस्तु, बहु सम्यक्। किं किं शिक्षितवती अस्ति वेदे? अधुना वयं ललितासहस्रनामं, विष्णुसहस्रनामं, त्रिशती शिक्षितवान् अभवन्। अधुना अहं वेद आरम्भं करोमि, गणपति अथर्वणशीर्षम्।
स्वरज्ञानम् अति आवश्यकं. यथा सम्यक् न भवति तद् अपराधं भवति. So आम्. I have to be careful about it. Yeah. सत्यम्. इदानीं प्रारम्भकक्षायां भवती संस्कृतं शिक्षितवती. संस्कृतं शिक्षित्वा किमपि प्रयोजनम् अभवत् वा भवती? एतत् व्याकरण वृद्धिं कर्तुं, वार्तालापं कर्तुम् अहं सङ्कोचं भाववत्. संस्कृतवृद्धिकारणेन अधुना अहम् आत्मविश्वासेन वार्तालापं कर्तुं शक्नोति भवत्याः शिक्षेण. अथवा अहं सङ्कोचम् अकुर्वन्, यदा जानामि समय अभावकारणे, समय सन्दर्भ अभावकारणात् अहं वार्तालापं कर्तुं न शक्नोमि. बट् अधुना अहं भवत्याः कक्षायां कारणेन अहं आत्मविश्वासेन वार्तालापं कर्तुं शक्नोमि. बहु सम्यक्. मम कक्षायाः विषये भवती कथं ज्ञातवती? गूगल् मार्गेण ज्ञातवान्. भवत्याः गृहे संस्कृतवार्तालापं करोति इति उक्तवान्. तत् श्रुत्वा अहं बहु सन्तोषम् अभवन्. धन्यवादः. स्वागतम्. प्रारम्भकक्षायाः अनुभवः कथम् आसीत्? प्रारम्भकक्षायाः अनुभवम् अति उत्तमम्. मम गृहपाठम् अति प्रियम्. गृहपाठ अभ्यासेन एव अहं मम व्याकरण उद्धारणं करोतुं शक्नोमि. यद्यपि अहं कारणाभावात् गृहपाठं न करोमि, तथापि भवत्याः सहायेन अहं ज्ञातुं शक्नोमि. भवत्या वचनं रोचकं. भवत्याः पाठक्रमं, भवत्याः पाठविधि, पाठ नोट्स्, सामग्री अति उत्तमम्. भवत्याः छात्रान् प्रति अति स्नेहं करोति. एतत् अति उत्तम गुणम्. भवती अति मधुरम्, अति सरलं, सुलभम्, अति दुर्लभम् आचार्या भवति. मम प्रिय आचार्य. धन्यवादः. कृतज्ञा अस्मि. धन्यवादः. कक्षां समाप्य इदानीं संस्कृतभाषायाः कौशलं कथम् अस्ति भवत्याः? भवती किं किं संस्कृते कर्तुं शक्नोति? अहं वार्तालापं कर्तुं यत्नं करोमि. व्याकरण प्रति निस्सङ्कोचेन अहं वाक्यानि लिखामि. सृजनात्मकं कथां लिखितुं शक्नोमि. एतानि भवत्याः शिक्षणेन उपलब्धम्. इदं न मम. कामपि कथां लिखितवती अस्ति वा भवती? अधुना मम समीपे नास्ति. अत्र अस्ति. क्षम्यताम्. अस्तु अस्तु. अनन्तरं भवती स्वयं कथां लिखितवती वा? ओ, बहु सम्यक्. अनन्तरं तत् प्रेषयतु. बहवः तत् संस्कृतं पठितुम् इच्छन्ति, परन्तु इच्छा अस्ति, परन्तु ते तदर्थं प्रयत्नं न कुर्वन्ति. केचन आरम्भं कुर्वन्ति, परन्तु मध्ये स्थगयन्ति. भवती अपि अन्ते अहं चिन्तयामि कार्यवशात् आगन्तुं न शक्तवती, परन्तु भवती
पाठान् सर्वान् दृष्टवती वा? अस्तु अस्तु बहवः संस्कृतपाठं स्थगयन्ति ये छात्राः लौकिककारणात् स्थगयन्ति ते भविष्ये पुनर् आगमिष्यन्ति एतः मम अनुभवम् अहमपि तदेव करोमि ये छात्राः समय अभावकारणे अथवा संस्कृतं कठिनम् इति चिन्तय संस्कृतपठनं त्यजन्ति अथवा स्थगयन्ति ते अन्येभ्यः छात्रेभ्यः सह अल्पसंख्या मित्रसमूहं कृतवान् एतत् समूहम् अति सहायं करोति इति मम अनुभवम् अपि प्रयत्नं विना किञ्चित् कार्यं न सिद्ध्यते भगवान् उच्यते श्रद्धावान् लभते ज्ञानम् अतः श्रद्धा विना किञ्चिदपि न लभ्यते नित्यं निरन्तरं विश्वासेन दृढसङ्कल्पेन ये छात्राः अनुष्ठानं कृतवान् तेन कौशलस्मृतिः परिवर्तनम् आप्नोति सेल् मेमरी कोश शक्तिः स्मृतिः परिवर्त्यते एकमासम् अतः मम अनुभवम् इति मया अनुभूतम् इति तो अवश्यं प्रयत्नं कुरु अहं ध्यानम् उपवासं प्राणायामम् अपि करोमि इदानीं कृत्वा चित्तशुद्धि भवति यदा चित्तशुद्धि भवति तदा सम्यक् पठितुं शक्नोमि अहं यथाशक्ति केनापि रूपेण नित्यपारायणम् अपि करोमि श्रावणं करोमि भगवद्गीता पारायणं ललिता सहस्रनामं विष्णु सहस्रनामम् अतः मम संस्कृतप्रति प्रेमं नित्यं वर्धते अहं दर्पण अग्रे स्थित्वा स्वयमेव प्रश्नं पृच्छामि स्वयमेव उत्तरं ददामि संस्कृते बहु सम्यक् एतत् मम अभ्यासम् तत् सम्भाषणं कर्तुं कोऽपि नास्ति चेत् दर्पणस्य पुरतः बाडम् अन्ते भवती अन्यत् किमपि वक्तुम् इच्छति वा? अहं भवत्याः उपदेशेन होमं करोमि नित्यहोमं करोमि अग्निहोत्रं करोति वा? अग्निहोत्रहोमं अग्निहोत्रहोमं करोमि अति सन्तोषं भवति बहु सम्यक् नलिनी महोदय अहं स्मरामि भवती कथामपि बहु सम्यक् वदति स्म अहं चिन्तितवती भवती शिक्षिका स्यात् इति बहु अभिनयपूर्वकं कथां भवती वदति स्म धन्यवादः अहं लिखितुं समर्थमस्मि वार्तालापं कर्तुं न शक्नोमि अहं प्रयत्नं करोमि यद्यपि अहं लेखनं मम अतिप्रियम् सर्वेषामपि एवमेव सर्वे एवमेव वदन्ति लिखितुं शक्नोमि वार्तालापं कर्तुं कष्टाय तदर्थम् अभ्यासः आवश्यकः संस्कृतार्थम् एक अत्र किम् इत्युक्ते वक्तुं बहु जनाः न मिलन्ति अतः तत् अति दुर्लभम् परन्तु इदानीं चिन्ता नास्ति किञ्चित् यूट्यूब् एतादृशम् अस्ति तत्र किमपि श्रोतुं शक्यते अनन्तरं वार्ताः संस्कृतवार्ताः भारतसर्वकारस्य तदपि इदानीं यूट्यूब् मध्ये अपि श्रोतुं शक्यते
अतः परन्तु श्रवणम् एकं, परन्तु यदि वार्तालापं वदामः कर्तुं नेच्छेम। अहं DD न्यूस् संस्कृत न्यूस् अपि दृश्यामि। प्रतिदिनं DD मध्ये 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 संस्कृते न्यूस् समाचारं अति रोचकम्। बहु सम्यक्। बहु धन्यवादः नलिनी महोदय, भवती धन्यवादः। समयं भवत्याः बहु कार्याणि, यद्यपि भवती निवृत्ता इति उक्तवती तथापि भवती कार्यं करोति। बाडं भवत्कृपया अहं संस्कृतं वृद्धि कर्तुं शक्नोमि। धन्यवादाः। बहु धन्यवादाः। भवती मम कक्षायाम् आगतवती तदर्थमपि, अनन्तरम् अत्र छात्रालापम् आगत्य बहु सम्यक् उक्तवती, भवत्याः अनुभवम् अपि उक्तवती, तदर्थमपि बहु धन्यवादः। धन्योऽस्मि।